वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्राधिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। कृतेन अनेन अद्यतने आचार्य वसिष्ठ कृतं शिवदारिद्र्यदहन स्तोत्र पाठाख्येन कर्मणा कर्मणाधीश्वर भवानी शंकर महारुद्र महामृत्युंजय श्री भगवत्केदारेश्वर चरणारविन्दं प्रीयतां नमः। श्री साष्टांग शिवार्पणमस्तु। शिवायै इदं नमः। श्री साष्टांग जगदम्बार्पणमस्तु। अम्बा प्रियतां नमः। हर ओं तत्सत्, हर ओं तत्सत्, हर ओं तत्सत्। बोलो केदारेश्वर महादेव की जय। सत्य सनातन वैदिक धर्म की जय। ओम नमः पार्वती पतये। शिव हर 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 महादेव शंभो।